हिरण्यगर्भो हेमाङ्गो हिरण्यश्मश्रुरिसिता हिरण्यकेशो हिमः हेमवासा हिदैक्षणः आदित्यमण्डलान्तस्थो मोदमानः समूहनः सर्वात्मा जगताधारः सन्निधि सारवान् स्वभूको गोपतिर्गोहितो गोमे केशवः किन्नरस्वेश्वरः मायी माया विकृतिकृत् महेशानो महामगः ममामिमि मुमो म्रो म्रोरो म्लो म्लू मेमैं तदैव स मोमौ बिन्दुर्विसर्गस्य हरस्वो दीर्घः ब्लुदस्वरः उदात्त च सानुदात्त स्वरितः प्रथयस्तथा गं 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 ञं स सं सं जं जं ञं डं डमेव स डं डं णं दं तं सदं सदं नं भं भं भवेव सा भं मं यं रं लं सवं ससं शंसं हं हळमेव सा क्षं यमो व्यज्जनो जिह्वा मूलियोर्त विसर्गवान् उपत्मानीय इति स संयुक्ताक्षरमेव स